ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यै ॐ नमः शिवाय। ॐ ॐ ॐ श्रीगुरुभ्यो नमः। मोगिलिचर्ल वेणुगोपाल दत्तात्रेय नमः। ॐ श्री दक्षिणामूर्ति स्वामिने नमः। वेदसार दक्षिणामूर्ति स्तोत्रम्। कृतसकलमुनीन्द्रं चारुहासं सुरेशं वरजलनिधिसंस्थं शास्त्रवादीषु रम्यं सकलविबुधवन्द्यं वेदवेदाङ्गवेद्यं त्रिभुवनपुरराजं दक्षिणामूर्तिमीडे। विदितनिखिलतत्त्वं देवदेवं विशालं विजितसकलविश्वं चाक्षमालासुहस्तं प्रणवपरविधानं ज्ञानमुद्रां दधानं त्रिभुवनपुरराजं दक्षिणामूर्तिमीडे। विकसितमतिदानं मुक्तिदानं प्रधानं सुरनिकरवदन्यं कामितार्थप्रदन्तं मृतिजय ममदादिं सर्वभूषा विभूषं त्रिभुवनपुरराजं दक्षिणामूर्तिमीडे। विगतगुणजरागं सिद्धपादाम्बुजन्तं त्रिनयनमुरमेकं सुन्दरारामरूपं रविहिमरुचिनेत्रं सर्वविद्यानिधीशं त्रिभुवनपुरराजं दक्षिणामूर्तिमीडे। प्रभुमवनतधीरं ज्ञान प्रभुमवनतधीरं ज्ञानगम्यं नृपालं सहजगुणवितानं शुद्धचित्तं शिवांशं भुजगगलविभूषं भूतनाथं भवाख्यं त्रिभुवनपुरराजं दक्षिणामूर्तिमीडे। इति वेदसारदक्षिणामूर्तिस्तोत्रं सम्पूर्णम्। ॐ श्री दक्षिणामूर्तिस्वामिने नमः। दक्षिणामूर्ति द्वादशनामस्तोत्रम् अद्य करिष्ये नमः। अथ दक्षिणामूर्ति द्वादशनामस्तोत्रं। प्रथमं दक्षिणामूर्ति, द्वितीयं मुनिसेवितः, ब्रह्मरूपे तृतीयं च चतुर्थं तु गुरोत्तमः, पञ्चमं वटमूलस्थः, षष्ठं वेदप्रियस्तदा, सप्तमं तु महायोगी, अष्टमं त्रिजगद्गुरुः, नवमं च विशुद्धात्मा, दशमं कामितार्ददः, एकादशं महातेज, द्वादशं मोक्षदायकः। द्वादशैतानि नामानि सर्वलोकगुरोः खलौ यः पठे नित्यमाप्नोति नरो विद्यामनुत्तमाम्। इति दक्षिणामूर्ति द्वादशनामस्तोत्रं सम्पूर्णम्। ॐ दक्षिणामूर्ति स्वामिने नमः। ॐ श्री दक्षिणामूर्ति स्वामिने नमः। दक्षिणामूर्ति अष्टोत्तरशतनामावलि अद्य करिष्ये नमः। ॐ विद्यारूपिणे नमः। ॐ महायोगिने नमः। ॐ शुद्धज्ञानाय नमः। ॐ पिनाकधृते नमः। ॐ रत्नालङ्कार सर्वाङ्गाय नमः। ॐ रत्नमालिने नमः। ॐ जटाधराय नमः। ॐ गङ्गाधराय नमः। ॐ अचलवासिने नमः। ॐ महाज्ञानिने नमः। ॐ समाधिकृते नमः। अप्रमेयाय नमः। ॐ योगनिधये नमः। ॐ तारकाय नमः। ॐ भक्तवत्सलाय नमः। ॐ ब्रह्मरूपिणे नमः। ॐ जगद्व्यापिने नमः। ॐ विष्णुमूर्तये नमः। ॐ पुरातनाय नमः। ॐ वृषवाहाय नमः। ॐ जन्मधारिणे नमः। ॐ पीताम्बरविभूषणाय नमः। ॐ मोक्षनिधये नमः। ॐ मोक्षदायिने नमः। ॐ ज्ञानवारधये नमः। ॐ विद्याधारिणे नमः। ॐ शुक्लतनवे नमः। ॐ विद्यादायिने नमः। ॐ गणाधिपाय नमः। ॐ पापसंहर्त्रे नमः। ॐ शशिमौलये नमः। ॐ महास्वराय नमः। ॐ रामप्रियाय नमः। ॐ अव्ययाय नमः। ॐ साधवे नमः। ॐ सर्वदेवैरलङ्कृताय नमः। ॐ हस्ते वह्निधारकाय नमः। ॐ श्रीमते नमः। मृगधारिणे नमः। ॐ शङ्कराय नमः। यज्ञनाथाय नमः। ॐ क्रतुध्वंसिने नमः। यज्ञभोक्त्रे नमः। ॐ यमान्तकाय नमः। ॐ भक्तानुग्रहमूर्तये नमः। ॐ भक्तसेव्याय नमः। ॐ वृषध्वजाय नमः। ॐ भस्मोद्वलितविग्रहाय नमः। ॐ अक्षमालाधराय नमः। ॐ हराय नमः। ॐ त्रयीमूर्तये नमः। ॐ परब्रह्मणे नमः। ॐ नागराजालङ्कृताय नमः। ॐ शान्तरूपाय नमः। ज्ञानिने नमः। ॐ सर्वलोकविभूषकाय नमः। ॐ अर्धनारीश्वराय नमः। ॐ देवाय नमः। ॐ मुनिसेव्याय नमः। ॐ सुरोत्तमाय नमः। ॐ व्याख्यानकारकाय नमः। ॐ भगवते नमः। ॐ अग्निचन्द्रार्कलोचनाय नमः। ॐ जगत्सृष्टे सृष्टे नमः। ॐ जगद्गोप्त्रे गोप्त्रे नमः। ॐ जगद्वंशिने नमः। ॐ त्रिलोचनाय नमः। ॐ जगद्गुरवे नमः। देवाय नमः। ॐ महानन्दपरायणाय नमः। ॐ जटाधारकाय नमः। महायोगवते नमः। ॐ ज्ञानमालालङ्कृताय नमः। ॐ व्योमगङ्गाजलकृत स्नानाय नमः। ॐ शुद्ध संयम्यक्षिताय नमः। ॐ तत्त्वमूर्तये नमः। ॐ महासारसत्त्वप्रदाय ॐ महासारस्वतप्रदाय नमः। ॐ व्योममूर्तये नमः। ॐ भक्तानामिष्टकामफलप्रदाय नमः। ॐ वरमूर्तये नमः। ॐ चिस्वरूपिणे नमः। ॐ तेजमूर्तये नमः। नामयाय नमः। ॐ वेदवेदाङ्गदर्शनतत्त्वज्ञाय नमः। ॐ चतुष्षष्टिकलानिधये नमः। भवरोगभयहर्त्रे नमः। ॐ भक्तानामभयप्रदाय नमः। ॐ नीलग्रीवाय नमः। ललाटाक्षाय नमः। ॐ गजचर्मविराजिताय नमः। ॐ ज्ञानदाय नमः। ॐ कामदाय नमः। ॐ तपस्विने नमः। विष्णुवल्लभाय नमः। ॐ ब्रह्मचारिणे नमः। ॐ सन्यासिने नमः। गृहस्थाय नमः। आश्रमकारकाय नमः। ॐ श्रीमतां श्रेष्ठाय नमः। ॐ सत्यरूपाय नमः। ॐ दयानिधये नमः। ॐ योगभट्टाभिरामाय नमः। ॐ वीणाधारिणे नमः। ॐ सुचेतनाय नमः। ॐ मतिप्रज्ञासुधारकाय नमः। ॐ मुद्रापुस्तकस्थाय नमः। ॐ वेतालादिपिशौचौघ पिशाचौघराक्षसौघ विनाशकाय नमः। ॐ सुरार्चिताय नमः। ॐ इति श्री दक्षिणामूर्ति अष्टोत्तरशतनामावली सम्पूर्णं। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। ॐ शान्ति शान्ति शान्ति। स्वस्ति।